36, 32, 33, 34, 35 किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च तायिमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः सदैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान्नाहन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्या राज्यस्य हेतोः किं नो महे कृते निहत्या धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन।